नारद उवाच प्रणाम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयिष्कमार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्दकं लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूमवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमन्त विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादश सैतानि नामानि त्रिसंध्या यः पते नरः न च विघ्नभयं तस्या सर्वसिद्धिकरं परम् विद्याद्दिलभते विद्यां धनाद्दिलभते धनां पुत्राद्दिलभते पुत्रान् मोक्षाद्दिलभते गतिं जपेद् गणपतिस्तोत्रं शर्भिर्मसे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टोभ्यो ब्राह्मणेभ्यश्च लिखित्वय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे संकटनाशनं नाम गणेशस्तोत्रं सम्पूर्णम्।